शीतकालीन सत्रस्य द्वितीये दिने लोकसभायां जम्मू-कश्मीर सम्बद्धं महत्वपूर्णं विधेयकद्वयं सूचीबद्धं। राज्यसभायां देशस्य आर्थिक स्थितिम् आलक्ष्य समाचरेत् अल्पकालिकी चर्चा। राजस्थाने विधानसभा निर्वाचनस्य परिणामघोषणानन्तरं प्रशासनरचनार्थं गतिविधयः तत्र तीव्रीभूताः। राजस्थानस्य भाजपा प्रभारी अध्यक्षः च अमितशाहं जेपी नड्डा वर्यं च मिलितवन्तौ। तावत् राजस्थाने कांग्रेस दलस्य विधायकदलोपवेशनम् अद्य। चक्रवातात् मिग्जॉम इति कारणात् आन्ध्रप्रदेश तमिलनाडु राज्ययोः अनेकभागेषु प्रचण्डवृष्टिः। चक्रवातस्य अद्य आन्ध्रप्रदेशे नेल्लोर मछलीपट्टनम स्थलयोः मध्ये संघट्टस्य संभावना। त्रिदिनात्मिकीं यात्राम् उद्दिश्य भारतं समागच्छेत् केन्या राष्ट्रपतिः विलियम सामोई रूटो। प्रधानमन्त्रिणा मोदिना समं समाचरेत् मेलनं। राष्ट्रपतिभवने भवेत् तदीयम् औपचारिकं स्वागतम्। मलेशिया देशे अद्य प्रभृति कनिष्ठ हॉकी विश्वचषक प्रतियोगितायाः प्रारम्भः। भारतम् अद्य दक्षिण कोरिया दलं सम्मुखीकुर्यात्। भारतस्य कामना जयेन समं कुर्यात् प्रतियोगितायां समारम्भम्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। संसदः शीतकालिकसत्रस्य अद्य द्वितीयः दिवसः अस्ति। लोकसभायां केन्द्रीय गृहमन्त्री अमितशाहः जम्मूकश्मीरारक्षि संशोधनविधेयकम् अथ जम्मूकश्मीर पुनर्संघटन संशोधनविधेयकं चर्चार्थम् अभ्युपगमनार्थं च प्रस्तोष्यति। संशोधन विधेयकद्वयस्य उद्देश्यं जम्मूकश्मीरस्य विधानसभायाम् अनुसूचित जनजातीनां कृते आरक्षणप्रदानम् अस्ति। सममेव विस्थापितेभ्यः कश्मीरवासिभ्यः द्वयोः सदस्ययोः कृते पाकिस्तानाधिकृत कश्मीरात् विस्थापिताय सदस्याय उपराज्यपालेन मनोनीत्यर्थम् अपि अत्र प्रावधानं प्रस्तुतम् अस्ति। एतदतिरिच्य राज्यसभायां प्रश्नकालानन्तरं मध्याह्ने 12 वादनात् देशस्य आर्थिकीं स्थितिम् आलक्ष्य एका अल्पकालिकी चर्चा अपि भवेत्। प्रधानमन्त्री नरेन्द्र मोदी गतदिने आयोजिते सिन्धुदुर्गे नौसेना दिवस समारोहे मुख्यातिथित्वेन उपस्थितः अभवत्। कार्यक्रमस्थलं सम्प्राप्ते सति प्रधानमन्त्रिणे नौसेनायाः सैनिकाः सैन्यसम्माननं प्रदत्तवन्तः। प्रधानमन्त्री नरेन्द्र मोदी गतदिने राजकोट दुर्गं सम्प्राप्य छत्रपति शिवाजी महाराज वर्यस्य प्रतिमायाः अनावरणं कृतवान्। प्रधानमन्त्री छत्रपति शिवाजी महाराज वर्याय श्रद्धा सुमनाञ्जलिम् अपि समर्पितवान्। प्रधानमन्त्री नरेन्द्र मोदी सिन्धुदुर्गे एकस्याः प्रदर्शिन्याः अपि शुभारम्भं कृतवान्। प्रदर्शनीं च अवलोकितवान्। प्रदर्शिन्यां छत्रपति शिवाजी महाराज सम्बद्धाः स्मृतयः संकलिताः आसन्। राजस्थाने विधानसभा निर्वाचनस्य परिणामानां घोषणानन्तरं तत्र प्रशासनरचनार्थं गतिविधयः तीव्रीभूताः। नूतने भाजपा दलस्य प्रशासने मुख्यमन्त्रिणः नामनिर्णयार्थं तत्र विचारः विधीयमानः अस्ति। एतदर्थं जयपुरतः दिल्लीं यावत् मन्त्रणाः समाचर्यमाणाः सन्ति। एतस्यां श्रृङ्खलायां गतदिने नवदिल्ल्यां राजस्थानस्य भाजपा प्रभारी अरुणसिंहः, प्रदेशस्य भाजपा दलाध्यक्षः सीपी जोशी, भाजपा दलाध्यक्षं जेपी नड्डा इत्येतम् अथ गृहमन्त्रिणम् अमितशाहं मिलितवन्तौ। विधायकदलस्य उपवेशनार्थं साम्प्रतं यावत् न कश्चन निर्णयः समागतः। अत्रान्तरे गतदिने प्रायः 24 विधेयकाः
पूर्वमुख्यमन्त्रिपदासीनां वसुन्धरा राजे इत्येतां मिलितवन्तः। मिजोरम राज्ये सत्ता परिवर्तनं सञ्जातं। तत्र JPM अर्थात् जोरम पीपल्स मूवमेंट इत्येतेन दलेन स्पष्टं बहुमतं समधिगतम् अस्ति। 27 आसनेषु विजयानन्तरं दलपक्षतः मुख्यमन्त्रिपदप्रत्याशिः लालदुहोमा इत्येषः अतीव प्रसन्नः दृष्टिं गतः। लालदुहोमाः उक्तवान् यत् मिजोरम राज्यस्य जनता तं गतवर्षे एव चितवती आसीत्। ध्येयं यत् तत्रत्या जनता प्रागेव सूचिता आसीत् यत् जोरम पीपल्स मूवमेंट इति दलं सत्तां प्राप्नोति चेत् लालदुहोमाः मुख्यमन्त्रिपदभारं सम्भालयिष्यति। केन्या देशस्य राष्ट्रपतिः विलियम सामोई रूटो भारतस्य 3 दिवसीय यात्रायै अद्य मध्याह्ने नवदिल्लीम् आगच्छेत्। सः उच्चस्तरीय प्रतिनिधिमण्डलेन सहकृतः भविष्यति। केन्या राष्ट्रपतेः इयं भारतस्य प्रथमा यात्रा अस्ति। श्वः राष्ट्रपतिभवने तस्य औपचारिकं स्वागतं भवेत्। सः श्वः प्रधानमन्त्रिणा नरेन्द्रमोदिना सह संवादमपि कुर्यात्। सायंकाले सः राष्ट्रपतिपदासीनया द्रौपदी मुर्मू इत्यनया सह मिलेत्। अनया यात्रया उभयोः देशयोः द्विपक्षीयसम्बन्धाः सुदृढाः भविष्यन्ति इति अनुमीयमानम्। दिल्ल्याम् आयोज्यमानं भारतीय सांस्कृतिक संबंध परिषदः नॉलेज इंडिया विजिटर्स प्रोग्राम इति कार्यक्रमं विदेशमन्त्री डॉक्टर एस जयशंकरः सम्बोधितवान्। विदेशमन्त्री उक्तवान् यत् अद्य भारत शब्दः एकस्मिन् व्यापकरूपे सम्पूर्णविश्वस्य सम्मुखं स्थापयामः। We speak about Bharat today. It is also in many ways linked to, I would say, a change in the way in which we look ahead. Typically, governments look at the term that awaits them. So the thinking of a government runs from an election to an election. And in that country, at best, that is a 5-year plan that you can have. Today we are talking about an Amrit Kaal, a 25-year vision where we actually think that we would see a remarkable transformation in our country. मिग्जॉम चक्रवातः गंभीररूपेण परिवर्तितः। एतस्मात् कारणात् मध्य आन्ध्रप्रदेश तमिलनाडु राज्ययोः अनेकेषु भागेषु अतिवृष्टिः भवति। ऋतुविज्ञानविभागानुसारम् अद्य मध्याह्नं यावत् भवताला क्षेत्रे आन्ध्रस्य दक्षिणतटं यावत् प्राप्तुं शक्नोति इति सम्भावना अस्ति। अस्मिन् अवधौ प्रायः 100 किलोमीटर प्रति होरात्मकस्य तीव्रगत्या वायुवेगः भविष्यति इत्याकल्यते। अद्य तमिलनाडु राज्यस्य उत्तरभागे पुदुच्चेर्याम् अतिवृष्टेः अनुमानम् अस्ति। तेलंगाना राज्ये अपि अतिवृष्टिः भवितुं शक्नोति। ओडिशा राज्यस्य दक्षिणक्षेत्रेषु श्वः यावत् अतिवृष्टेः अनुमानमस्ति। धीवरेभ्यः समुद्रतटं निकषा न गन्तुं सञ्चेतना प्रशासनेन प्रदत्ता अस्ति। ह्यः प्रभृति भारतीय सांस्कृतिक संबंध परिषदा आयोज्यमानस्य नॉलेज इंडिया विजिटर्स प्रोग्राम इत्यस्य आरम्भः जातः अस्ति। यत्र 39 देशेभ्यः आगताः 75तः अपि अधिक प्राच्यविदः संस्कृतज्ञादयः एकत्रिताः सन्ति। भारतीय सांस्कृतिक संबंध परिषदः महानिदेशकः कुमार तुहिनः एतस्मिन् विषये विज्ञापितवान्। अत्र ये ICCR का इस तरह का एक पहला और अनूठा प्रयास है जिसमें हम लोगों ने यह कोशिश की है कि दुनिया के विभिन्न देशों से जो लोग इंडिया की पढ़ाई से संबद्ध हैं उनको भारत बुलाएं और उनसे हम लोग 3 काम करें। एक तो हम उनसे कनेक्ट करें, दूसरा उनको हम लोग कंसल्ट करें और तीसरा हम लोग उनसे बाद में कोलैबोरेट करने की कोशिश करें। हमारे जो ये एक्सपर्ट हैं ये लोग प्रायः 5 मुख्य क्षेत्रों में काम कर रहे हैं। एक तो है हिंदी, संस्कृत, बुद्धिस्ट स्टडीज़, इंडिया स्टडीज़ और परफॉर्मिंग आर्ट्स से लिंक्ड हैं। तो
जैसा कि आप सबों को मालूम हुआ कि बाहर में ये जो भारत के विषय पे काम कर रहे हैं, ये लोग हमारे मित्र हैं, लेकिन इन लोगों को थोड़ी मदद चाहिए इस संबंध में कि हम लोग इनके काम को जानें और इनको काम करने में कोई दिक्कतें आ रही हैं तो उनको दिक्कतों को समझने का और यथासंभव उसको हम लोग दूर करने का प्रयास करें। अत्र तावत् भारतीयज्ञानपरम्परायाः विषये एतस्य अभियानस्य राष्ट्रियः संयोजकः प्रोफेसर GS मूर्तिः अस्मदीयसहयोगिना नारायणदत्तमिश्रेण सह विशिष्य विज्ञापितवान्। भारतीय सांस्कृतिक संबंध परिषदा विशिष्टम् उपवेशनं विशिष्टं सम्मेलनमेकम् आयोज्यमानमस्ति। वस्तुतः यत्र प्राच्यविदः अथवा संस्कृतज्ञाः देशविदेशतः आगताः ये सन्ति ते सर्वे अत्र विचारं विमर्शं च कुर्वन्तः सन्ति। अद्य राष्ट्रीय ज्ञानपरम्परा वस्तुतः भारतीय ज्ञानपरम्परा या अस्ति एतस्य अभियानस्य राष्ट्रीयसंयोजकः यः अस्ति प्रोफेसर GS मूर्तिवर्यः अस्मत् सविधे सः इदानीम् आगतः अस्ति। तेन सह वार्तां कुर्मः। अथ इतः अनन्तरं ज्ञास्यामः यत् किं वस्तुतः अत्र सम्मेलने प्रचलति अथ संस्कृतज्ञानपरम्परा भारतीयज्ञानपरम्परा यः वर्तते विशिष्टं यद् वर्तते अभियानं तत्र किं किं जायमानमस्ति। आदौ स्वागतं महोदय। सर्वेभ्यो नमो नमः। नमस्ते महोदय। वस्तुतः अहं ज्ञातुकामः प्रथमतः यत् भारतीया ज्ञानपरम्परा या अस्ति सा कथमिव सम्मेलनादिभिः तत्र उत्कृष्टशिखरं प्रति तत्र नीयते। इदानीं भवान् जानाति अस्माकं राष्ट्रीयशिक्षानीति अनुगुणं यथा वयं तत्र रूटेड्नेस् इन् इण्डिया इति भारतीयतत्त्वम् आनेयुः इति अस्ति। तत्र कथम् आनयिष्यामः इति चिन्तयामः चेत् अस्माकं भारतीयज्ञानदृष्टिः भारतीयज्ञानपरम्परा भारतीय ज्ञानपरम्परा यस्य लौकिकप्रयोजनम् एतानि त्रीणि विषयानि वयं तत्र स्थापयामः चेत् एव तद् विषयम् अग्रे नेतुं शक्नुमः। अतः तत्र बहवः कार्याणि प्रचलन्ति। एतस्य भविष्यं कथमिव स्यात् पञ्चवर्षाभ्यन्तरम् अथवा पञ्चवर्षानन्तरं? पञ्चवर्षानन्तरे तु वयं द्रष्टुं शक्नुमः तत्र एतत् मेन् स्ट्रीम् एजुकेशन् मध्ये IKS भारतीयज्ञानपरम्परा मेन् स्ट्रीम् यथा इदानीं वयं केमिस्ट्री एतत् सर्वं पठामः तथा एव तत्रापि सर्वत्र भारतीयज्ञानपरम्परा विषयानि भविष्यन्ति। अनन्तरम् उद्योगविषये अपि एतद् विषयं तु आध्यात्मिकविषये एव न प्रायोगिकप्रासङ्गिकलौकिक एतत् प्रयोजनाः अपि सन्ति विषयाः सन्ति प्रयोजनमपि अस्ति इति तदा विस्पष्टेन सर्वं ज्ञातुं शक्यन्ते द्रष्टुं शक्यन्ते। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।